षडाननं कुङ्कुमरक्तवर्णं महामतिं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरसैन्यनादं गुहं सदाहं शरणं प्रपद्ये। ॐ श्री सुब्रह्मण्यस्वामिने नमः। ॐ स्कन्दाय नमः। ॐ गुहाय नमः। ॐ षण्मुखाय नमः। ॐ फालनेत्रसुताय नमः। ॐ प्रभवे नमः। ॐ पिङ्गलाक्षाय नमः। ॐ कृत्तिकासूनवे नमः। ॐ सिकिवाहनाय नमः। ॐ द्विषड्भुजाय नमः। ॐ द्विषण्नेत्राय नमः। ॐ शक्तिधराय नमः। नमः शूराय च भिन्नते नमो वर्मिणे च भगुधिने नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निषक्षिणे धृमते च नमस्तीक्ष्णे च वेदायुधिने च नमस्वायुधाय सुधन्वरे च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशुण्डाय च कूप्याय च पथ्याय च नमो वर्ष्याय च वर्ष्याय च मेघाय च विद्युताय च वीर्याय च गव्याय च नमो वाक्याय च रेष्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे तमयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च सूर्याय च नमः पाद्याय च पाद्याय च नमः नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः शस्याय च फेन्याय च नमः शिखर्याय च सर्वाभ्याय च नमः इर्ष्याय च सर्वस्याय च नमः शिखमुचनाय च चरणाय च नमः प्रवर्धिने च पुनस्तये नमो भोक्त्याय च कृत्याय च नमः सर्व्याय च जेज्याय च नमः कार्याय च कर्मरेष्ठाय च नमो हृदयाय च पुष्प्याय च नमः पाकुषभ्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोक्याय च चौरभ्याय च नमः ऊर्व्याय च ऊर्म्याय च नमः साक्षाय पीयुषे अघोरे अस्य दत्त्वा नोहन्तेभ्यो करं नमः प्रमुञ्चधन्वनस्ममुभयोरात्मयोऽभ्यां यास्तते अस्य पराता भगवो भव अवदत्यधनुस्मगोतः साक्षते शुभे निशीद्य मुखा शिवो नः सुमना भव विजृम्भनः पपद्यनो विषयो बाणवागुं अनेशन्नस्येष आहुरस्य निचक्रैः यानेः कृष्णमहस्ते बभूवते नमो तयास्मान् विश्वतस्त्वमयक्ष्मया नमस्ते अस्वायुधाय कान्ताय दुष्टरे तुपाभ्यां नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतु।